श्री गुरुभ्यो नमः। परिभाषेन्दु शेखर ग्रंथे गौणमुख्ययोः मुख्ये कार्यसंप्रत्ययः इति परिभाषां पठामः। पूर्वमेव गतकक्ष्यायां किञ्चित् पाठितं। तत्र अयं न्यायः कुत्र प्रवर्तते इति विवरणवेलायाम् एवं वाक्यं लभ्यते। किञ्चायं न्यायः न प्रातिपदिककार्ये इति। इत्युक्ते व्याकरणशास्त्रे यदा प्रातिपदिकम् उद्दिश्य किञ्चित् कार्यं क्रियते तदानीं गौणमुख्यपरिभाषा न स्वीक्रियते। यदा तावत् पदम् उद्दिश्य किञ्चित् कार्यं क्रियते तदा एव इयं परिभाषा प्रवर्तते इति उक्तम्। पदम् उद्दिश्य इत्यपि यत्र सूत्रे पदम् उद्दिश्य कार्यम् अस्ति किञ्च तत्र सूत्रे यदि एकः शब्दस्य स्वरूपं गृहीतम् उपात्तं स्यात्। उपात्तं नाम गृहीतं, सूत्रे उच्चरितं स्यात् कश्चन शब्दः। कीदृशशब्दः इत्युक्ते आनुपूर्वी विशिष्टरूप तदुक्तं, किन्तु उपात्तं विशिष्य अर्थोपस्थापकं विशिष्टरूपम् इति एतत् तृतीयं। शब्दः सूत्रे गृहीतः उच्चरितः स्यात्, आनुपूर्वी विशिष्टशब्दः स्यात्। स च शब्दः विशेषेण कस्यचित् अर्थस्य अथवा केषाञ्चित् अर्थानां प्रतिपादकः स्यात् सः शब्दः। तादृशपदकार्यं यत्र तादृशम् उद्दिश्य तादृशं पदम् उद्दिश्य यत् कार्यं तत्र एव गौणमुख्ययोः मुख्यकार्यसंप्रत्ययः इति उक्तम्। तत्र कारणमुक्तं। किमर्थं प्रातिपदिकविषये इयं परिभाषा न प्रवर्तते इति पृष्टे कारणम् उक्तम्। इदानीं गौणमुख्यपरिभाषायां गौणार्थः मुख्यार्थः इति द्वौ अर्थौ प्राप्तयोः द्वयोः अर्थयोः मध्ये मुख्यार्थः एव ग्राह्यः, गौणार्थः न ग्राह्यः इति किल अनया परिभाषया उच्यते। आम्, उभयोः अपि अर्थयोः प्राप्तिः कदा भवति इत्युक्ते यदा एकं पदं परिनिष्ठितं भवति, परिनिष्ठितस्य तस्य पदस्य पदान्तरेण साकं प्रयोगः, तदानीं यदि अन्वयः न भवति अथवा तात्पर्यं न जायते तदानीमेव वयं किं कुर्मः, एकस्य पदस्य अर्थं तावत् वास्तविकम् अर्थं त्यक्त्वा अन्यम् अर्थं वयं स्वीकुर्मः। तदानीमेव लक्षणायाः प्रसक्तिः विद्यते, तदानीमेव लाक्षणिकस्य अर्थस्य प्राप्तिः विद्यते, तदानीमेव द्वयोः अर्थयोः प्राप्तिः। तादृशसन्दर्भे एव द्वयोः अर्थयोः प्राप्तिः। इत्युक्ते मुख्यार्थस्य गौणार्थस्य इति उभयोः अर्थयोः कस्मिन् सन्दर्भे प्रसक्तिः विद्यते इति पृष्टे पदपरिनिष्पत्यनन्तरं यदा तावत् कुत्रचित् लक्षणा इत्येव इति न, लक्षणादिकम् आश्रीयते तदानीमेव तदुक्तम्। अत्र गौणं नाम कीदृशम् इति उक्तम्। अप्रसिद्धत्वरूपं गौणत्वं, गौणलाक्षणिकत्वरूपं गौणत्वम् इति अत्र गौणशब्देन अप्रसिद्धगौणः शब्दः, सदृशलाक्षणिकः शब्दः इति एतावेव गृह्येते इति उक्तम्। तत् किं नाम लाक्षणिकं, सदृशलाक्षणिकं नाम किम्, अप्रसिद्ध गौणं नाम किम् इति तत्सर्वम् उक्तम्। एतद् भिन्नमपि गौणं विद्यते, केवलम् अप्रधानम् इति कारणात् गौणम् इति उच्यते व्यवहारे। तादृशगौणोपि शब्दः अस्ति इति उक्तं, परन्तु सः शब्दः अत्र न स्वीक्रियते इत्यपि उक्तम्। एवञ्च अप्रसिद्धः गौणशब्दः विद्यते किल, सः अपि अप्रसिद्धगौणशब्दः इति कदा भवति इत्युक्ते
तस्य शब्दस्य परिनिष्पत्त्यनन्तरमेव सः अप्रसिद्धगौणः भवति। सदृशलाक्षणिकश्च शब्दः कदा भवति इत्युक्ते तस्य शब्दस्य परिनिष्पत्त्यनन्तरमेव। गङ्गायां घोषः इति स्वीकुर्मः, तत्र गङ्गायां घोषः इति अस्ति। वस्तुतः गङ्गायाम् इति केवलं पदं यदा शृणुमः तदानीं तावत् गङ्गाशब्दस्य गङ्गाजलमेव अर्थः भवेत् अस्माकं। परन्तु गङ्गायां घोषः इति परिनिष्ठितस्य गङ्गायाम् इति पदस्य तीरम् इति अन्येन परिनिष्ठितेन पदेन साकं यदा सह प्रयोगः समभिव्याहारः तदानीमेव अन्वयः न भवति। इत्युक्ते गङ्गाम् आधारत्वेन आश्रित्य घोषः नैव भवितुमर्हति इति कारणात् अन्वय अनुपपत्तिः अथवा तात्पर्य अनुपपत्तिः एतत् सर्वम् आधारीकृत्य वयं किं कुर्मः, गङ्गायाम् इति शब्दस्य गङ्गायाम् इत्यत्र गङ्गाशब्दस्य गङ्गा तीरमित्यर्थः, एवञ्च गङ्गायाम् इत्यस्य गङ्गातीरे इत्यर्थः एवं निश्चिनुमः। एवं च तस्मिन्नेव सन्दर्भे गङ्गाशब्दस्य जलरूपः अर्थोपि प्राप्तः, गङ्गातीररूपः अर्थोपि प्राप्तः। गङ्गाजलरूपः अर्थः तावत् मुख्यः, गङ्गातीररूपः अर्थः तावत् गौणः। गौणः अर्थः कथं प्राप्नोति इत्युक्ते लक्षणाव्यापारेण प्राप्नोति। मुख्यार्थः कथं प्राप्नोति, शक्तिव्यापारेण प्राप्नोति। शक्त्या प्राप्तत्वादेव सः मुख्यः, लक्षणया प्राप्तत्वादेव अयं गौणः। एवञ्च गौणलाक्षणिकः शब्दः कदा भवति इत्युक्ते पदनिष्पत्त्यनन्तरमेव। पूर्वं प्रातिपदिककार्ये तावत् कुत्र इत्युक्ते गङ्गा ङि इति सप्तमी एकवचनं, तदानीं यदा प्रक्रियां कुर्मः तदानीं गङ्गाशब्दस्य गङ्गाजलमेव अर्थः। किं कारणं, तस्मिन् सन्दर्भे इतः परं तावत् घोषशब्दः प्रयुज्यते वा अन्यः कोऽपि शब्दः प्रयुज्येत वा इति तस्मिन् सन्दर्भे कस्मिन् सन्दर्भे प्रक्रियाकरणसन्दर्भे कोऽपि न जानाति। तदेव एकस्मिन् सन्दर्भे वदति, संस्कृत्य पदानि अन्वाख्यायन्ते तेषां यथेष्टं विनियोगः भवति, आहारपात्रं पात्रमाहार इति उच्यते। गङ्गायाम् इत्युक्ते केवलं गङ्गायाम् इति पदस्य निष्पत्तिः, तदनन्तरं घोषः इत्युक्ते घोषः इति पदस्य निष्पत्तिः। पृथक् पृथक् एवं रीत्या शब्दमञ्जर्यां यथा वा अस्माभिः पृथक् पृथक् शब्दाः पठ्यन्ते तद्वत् पृथक् पृथक् शब्दानां संस्काराः क्रियन्ते। कौमुद्यामपि पश्यन्तु, तत्र शब्दाधिकारः इत्युक्ते एकैकस्य शब्दस्य पृथक् पृथक् संस्कारः क्रियते। सम्पूर्णम् एकं वाक्यमादाय न संस्कारः क्रियते, न वा संस्कारं कुर्मः वयम्। अतः गङ्गायाम् इति तत्र प्रक्रियासमये गङ्गाशब्दस्य तस्य स्वतः वास्तविकः यः अर्थः स एव गृह्यते। एवञ्च तस्मिन् सन्दर्भे मुख्यार्थः एव प्राप्तः, गौणार्थस्य प्राप्तिरेव नास्ति। यदि गौणार्थस्य प्राप्तिः नास्ति तर्हि उभयोः अर्थयोः मध्ये गौणः न स्वीकर्तव्यः, मुख्यः एव स्वीकर्तव्यः इति वार्तायाः प्रसक्तिरेव नास्ति। अत एव वदति तत्र प्रातिपदिककार्ये इयं परिभाषा न इति। तत्सर्वं दृष्टम् अस्माभिः। परिनिष्ठितस्य पदान्तरसम्बन्धे हि कुत्र गौर्बाहीकः इत्यादौ किं भवति, परिनिष्ठितस्य गौः इत्यस्य पदान्तरेण बाहीकः इत्यनेन सम्बन्धः। गौः बाहीकः इत्यादौ गौणत्वप्रतीतिः, तदानीमेव गौणत्वप्रतीतिः भवति। यदि गौः तर्हि बाहीकः न भवितुमर्हति, यदि बाहीकः मनुष्यः तर्हि गौः न भवति। एवञ्च चतुष्पात् पशुरूपार्थः यदा स्वीक्रियते तदानीम् अन्वयः न भवति। तदानीं द्वितीय उपायं वयं स्वीकुर्मः। कः उपायः, लक्षणाव्यापारस्य आश्रयः। तेन गौः इति शब्दस्य गोसदृशः इति सदृशरूपे, गोसदृशरूपे अर्थे सः शब्दः लाक्षणिकः अस्ति। अत एव सः शब्दः गौणलाक्षणिकः इत्युच्यते, सदृशलाक्षणिकः इत्युच्यते। गौणत्वप्रतीतिः न तु प्रातिपदिकसंस्कारवेलायाम् इति कारणात्, इति हेतोः अन्तरङ्गत्वात् जातसंस्कारबाध अयोगः। अन्तरङ्गत्वात् कश्चन संस्कारः जातः। अन्तरङ्गः नाम कः,
इत्युक्ते गोसु इति विद्यते। इदानीं गो इति प्रातिपदिकं स्यात्। यदि प्रातिपदिकं तर्हि सः अर्थवत् स्यात्। गो इति अर्थवत् स्यात्, गो इति शब्दः अर्थवान् स्यात्। अर्थः नाम कः इत्युक्ते लोके गोशब्दः कथं प्रसिद्धः इत्युक्ते चतुष्पात् पशुपरतया प्रसिद्धः। एवञ्च गो इति शब्दस्य प्रसिद्धः अर्थः कः इत्युक्ते चतुष्पात् जन्तुः तादृश चतुष्पात् पशुमादाय सः अर्थवान् भवति। एवञ्च तादृश अयम् अर्थः तावत् अन्तरङ्गः। किं कारणम् इत्युक्ते इदानीं गोसदृशः इति अन्योपि कश्चन अर्थः, परन्तु सः कदा प्राप्नोति इत्युक्ते अन्येन पदेन साकं यदा समभिव्याहारः तदानीमेव गोशब्दस्य कः अन्यः अर्थः प्राप्नोति, बाहिकरूपः अन्यः अर्थः प्राप्नोति, गोसदृशरूपः अर्थः प्राप्नोति। एवञ्च उभयोः अर्थयोः मध्ये कयोः गोसदृशः इति एकः अर्थः, चतुष्पात् पशुः इति एकः अर्थः, उभयोः अर्थयोः मध्ये अन्तरङ्गः अर्थः कः इत्युक्ते पशुरूपः अर्थः। किं कारणं तत्र पदान्तरस्य प्रतीक्षां विना स्वतः एव अर्थं ददाति अयम्। अतः अन्तरङ्ग अर्थम् आदाय प्रथमं तावत् गोतोणित् इत्यत्र गोशब्देन गोतः इति गो इति प्रातिपदिकं गृह्यते। तस्मात् किं भवति, यः प्रत्ययः सः निद्वद्भावं प्राप्नोति। एवञ्च गो इति पश्वर्थक गोशब्दात् परस्य किं भवति निद्वद्भावे, तदनन्तरं गो इत्यस्य अचोन्यनिति इति वृद्धौ कृतायां गौ सु ऋत्वे विसर्गे च गौः इति भवति। इदानीं गौः इति बाहिकः इति पदेन सह प्रयुज्यते। तदानीं कश्चन पृच्छति, न अत्र गोतो णित् इति इतः पूर्वं भवता यत् कृतं तद् असाधु। किं कारणं, सूत्रे गोतः इति गोतो णित् इति गोतः इति गोशब्दः निर्दिष्टः, तस्य च तेन गोशब्देन द्वौ गोशब्दौ उपस्थितौ इत्युक्ते मुख्यार्थबोधकगोशब्दः गौणार्थबोधकगोशब्दः इति द्वौ शब्दौ उपस्थितौ। केन, सूत्रे प्रोक्त गोतः इति शब्देन अन्यौ द्वौ शब्दौ उपस्थितौ। तदानीं मुख्यार्थे एव किल यदा मुख्यार्थपरः गोशब्दः तद्विषये एव निद्वद्भावः भवति इत्युक्ते गौः चरति इत्यादौ एव निद्वद्भावः कर्तव्यः। गौः बाहिकः इत्यादौ भवद्भिः निद्वद्भावः आदृत्य निद्वद्भावः आदृत्य तत्र वृद्धिः कृता। अतः तद् असाधु इति कश्चन आक्षिपति। तदानीं वदति न अन्तरङ्गत्वात् सः संस्कारः जातः। कः संस्कारः, तत्र प्रत्ययस्य निद्वद्भावः वृद्धिः इति एते संस्काराः जाताः। किम् आधारीकृत्य, कथं वा अन्तरङ्गाः एते संस्काराः। कथम् अन्तरङ्गाः इत्युक्ते अन्तर्भूतनिमित्तकाः अन्तरङ्गाः इत्युक्ते इदानीमेव मया उक्तं गोशब्दस्य पशुरूपः अर्थः, गोशब्दस्य पशुरूप अर्थः कथं प्राप्तः इत्युक्ते स्वतः प्राप्तः। गोशब्दस्य बाहिकरूपः अर्थः इत्युक्ते गोसदृशरूपः अर्थः कदा प्राप्नोति इत्युक्ते यदा गोशब्दः बाहिकशब्देन प्रयुज्यते तदानीमेव। अतः बाहिकरूपः अर्थः बहिरङ्गः, बहिर्भूतनिमित्तकः इत्युक्ते प्रातिपदिकापेक्षया बहिर्भूतः तावत् अन्यः शब्दः। गो इति प्रातिपदिकापेक्षया बहिर्भूतः अन्यः शब्दः बाहिकः इति। यदा बाहिकः इति शब्दः प्रयुज्यते तदानीमेव किं प्राप्नोति, तत्र गोसदृशरूपः अर्थः प्राप्नोति इति सः बाहिकः, सः तावत् बहिरङ्गः। बहिर्भूतनिमित्तम् आश्रित्य यः प्रवर्तते सः बहिरङ्गः। अङ्गशब्दस्य निमित्तम् इत्यर्थः। अन्तरङ्गम्, अङ्गं नाम निमित्तम्। अन्तर्भूतं यत् निमित्तं तत् आश्रित्य यत् कार्यं प्रवर्तते तत् कार्यम् अन्तरङ्गम्। बहिर्भूतं यत् निमित्तं तत् आदृत्य निमित्तीकृत्य आश्रित्य यत् कार्यं प्रवर्तते तत् बहिरङ्गम्। एवञ्च अन्तरङ्गत्वात् यः संस्कारः जातः तस्य बाधः न भवति कदापि। भुक्तवन्तं प्रति मा भुङ्क्ताः इति ब्रूयात् किन्तेन कृतं स्यात् इत्युक्ते संस्कारः जातः, कार्यं समाप्तं, कार्यसमाप्त्यनन्तरं कार्यं न कर्तव्यम् इति निषेधः न प्रसरति। अतः तेन किं कः निश्चयः भवति, कः सिद्धान्तः भवति इत्युक्ते प्रातिपदिककार्ये इयं परिभाषा न प्रवर्तते।
अपि तु निष्पत्त्यनन्तरमेव इति एतावत्पर्यन्तं पूर्वकक्ष्यायाम् एव पाठितम्। इदानीं विस्तरशः पाठितम्। इदानीं श्वशुरसदृशस्य अपत्यम् इत्यर्थके श्वाशुरुः इत्यादौ अतयन्यः सिद्धये उपात्तम् इत्यादि अन्यत्र कश्चन कुत्रचित् आक्षेपः, कश्चन प्रयोगः लोके अस्माकम् इष्टः। इदानीं वैयाकरणानां चिन्तनप्रकारः कथं भवति इत्युक्ते लक्ष्यं लोके प्रसिद्धरूपाणि यथा वा इष्टानि तदनुकूलतया एव विचाराः भवन्ति, सिद्धान्तः एवमेव क्रियन्ते। इदानीं कश्चन प्रयोगः श्वाशुरिः इति। श्वाशुरिः इति श्वशुरस्य अपत्यं पुमान् श्वाशुरिः। श्वशुरः एकस्य पत्न्याः यः पिता विद्यते सः श्वशुरः इत्युच्यते। एवं श्वशुरस्य अपत्यं पुमान् इत्युक्ते यः श्यालः सः श्वाशुरिः इत्युच्यते। तत्र किं भवति इत्युक्ते अतयन्य इति सूत्रम्। अदन्तात् प्रातिपदिकात् तस्यापत्यम् इत्यर्थे इञ् प्रत्ययः। दशरथस्य अपत्यं पुमान् दाशरथिः इति भवति किल, तद्वत् अतः सूत्रे अतः इति पदम् अस्ति। अतः नाम ह्रस्व अकारात् इत्यर्थः। इञ् प्रत्ययः। एवञ्च ह्रस्व अकारात् इत्युक्ते प्रातिपदिकात् इति अनुवर्तते। सूत्रे अकारात् इति विद्यते, येन विधिः इत्यनेन अकारान्तात् इति भवति। एवञ्च ह्रस्व अकारान्तात् प्रातिपदिकात् इञ्। तर्हि श्वशुर इति ह्रस्व अकारान्तं प्रातिपदिकम् इञ् प्रत्ययः कार्येषु कृतेषु श्वासुरिः इति भवतु। अयं साधुः। अन्योपि प्रयोगः इष्टः। कश्चन वस्तुतः पत्न्याः पिता नास्ति, एवञ्च श्वशुरः नास्ति, परन्तु श्वशुरसदृशः अस्ति। अस्माभिः यथा वा वस्तुतः बाहिकः गौः नास्ति, अथापि गोसदृशः इति कारणात् बाहिकः गौः इति उच्यते। बाहिकं वयं गौः इति वदामः। तद्वत् अन्यः कश्चन श्वशुरः नास्ति, तथापि अस्मत् श्वशुरसदृशः अस्ति इति कारणात् वयं श्वशुरः इति तमपि वदामः। तस्य कश्चन अपत्यं, वास्तविकश्वशुरः न, श्वशुरसदृशस्य अपत्यं, तत्रापि अतयन्य इति सूत्रेण इञ् प्रत्यये कृते श्वाशुरुः इति रूपम् अस्माकम् इष्टं लोकप्रयोगः अस्ति इति स्वीकुर्वन्तु। इदानीं प्रश्नः, कः प्रश्नः? वास्तविकश्वशुरः तावत् मुख्यश्वशुरः, श्वशुरसदृशः अन्यः कश्चन तावत् गौणश्वशुरः। इत्युक्ते पत्न्याः यः पिता वास्तविकः, यः पिता विद्यते, तत्परः श्वशुरशब्दः मुख्यः। तत्सदृशः यः तत्परः यः श्वशुरशब्दः सः गौणः। एवमस्ति स्थितिः। अतयन्य इति सूत्रं विद्यते। ह्रस्व अकारान्तात् प्रातिपदिकात् इत्युक्ते एतदुभयम् अकारान्तम्। अयमपि श्वशुर इति अकारान्तः, सोऽपि श्वशुर इति अकारान्तः। एतदुभयं प्रातिपदिकमेव। तत्र उभाभ्यामपि इञ् प्रत्ययः भवति वा इति प्रथमं संशयः। तदानीम् इयं परिभाषा प्रवर्तते। यदि इयं परिभाषा तत्र प्रवर्तेत तर्हि किं भवति? यः तावत् श्वशुरसदृशः विद्यते, तत्र तद्विषये तस्य शब्दस्य विषये तावत् अतयन् इति इञ् न कर्तुं शक्नुमः, इञं न कर्तुं शक्नुमः। तर्हि तत्र इन् प्रत्ययः न भवति। वास्तविकश्वशुरस्य अपत्यं पुमानेव श्वासुरिः भवति, सः श्वासुरिः न भवति। तत्र अस्माकं तत्रापि इष्टं। किं कर्तव्यम्? अत एव नागेशः उक्तवान्, चिन्ता मास्तु, अत्र सूत्रे, कुत्र सूत्रे? अतयन् इति सूत्रे गौणमुख्यपरिभाषा न प्रवर्तते। कथं? मया किमुक्तम् इतः पूर्वं? यत्र किमुक्तं तत्र पदं तावत् उपात्तं स्यात्। उपात्तम् इत्युक्ते सूत्रे गृहीतं स्यात्। सूत्रे कथं गृहीतम्? अदन्तं प्रातिपदिकम् इत्येव उक्तम्। अदन्तं प्रातिपदिकं किम् इति विशेषेण न उक्तम्। अदन्तप्रातिपदिकानि बहूनि भवितुं शक्नुवन्ति। एवञ्च सूत्रे अत् इति पदं विद्यते किल, अदन्तम् इति पदं विद्यते किल, तत् विशिष्य तत्र कथं नास्ति, विशिष्टरूपं नास्ति। अदन्तम् इत्युक्ते श्वशुर इति
इदं प्रातिपदिकं यथा वा विशिष्टं विद्यते विशिष्टम् इत्युक्ते शकार वकार उकार शकार वकार अकार शकार उकार रेफ अकार रूप अनुपूर्वी विशिष्टं विद्यते इदं प्रातिपदिकं तथा विशिष्टं नास्ति तर्हि न अत् इत्युक्ते अकार तकार रूप अनुपूर्वी विद्यते अदन्तम् इत्युक्ते अकार तकार अकार नकार तकार अकार एवं रूप विशिष्ट अनुपूर्वी विद्यते इति चेत् न तत्र विशिष्य अर्थोपस्थापकं स्यात्। इदानीं पश्यन्तु सूत्रे यदि अग्नि इति पदं स्यात् तर्हि अग्नि इति पदम् अग्नि इति एतादृश अनुपूर्वी विशिष्टं शब्दम् उपस्थापयति। अग्नेर्ढक् इत्युक्ते सूत्रे विद्यमान अग्नि इति पदम् अग्नि इति शब्दमेव उपस्थापयति। परन्तु अदन्तप्रातिपदिकम् इत्युक्ते अदन्त इति पदं सूत्रे विद्यमान अदन्त इति पदं तावत् श्वशुर इति शब्दं तावत् श्वशुर शका तत्र प्रातिपदिकं तावत् श्वशुर इत्येवं रूपं स्यात् इति तथा न उपस्थापयति तथा न तादृश अर्थं न ददाति। तर्हि श्वशुर इति पदस्य प्रातिपदिकस्य कथं प्राप्तिः भवति इत्युक्ते अदन्तत्वात् प्राप्तिः विद्यते। अदन्तात् प्रातिपदिकात् इति सूत्रे उक्तं श्वशुर इति पदमपि श्वशुर इति प्रातिपदिकमपि प्राप्तं दशरथ इति प्रातिपदिकम् एवं बहूनि प्रातिपदिकानि प्राप्नुवन्ति। कथं श्वशुरत्वेन रूपेण इत्युक्ते श्वशुर इति एतादृश अनुपूर्वी विशिष्टत्वात् न प्राप्नोति अपि तु अदन्तत्वात् प्राप्नोति। श्वशुर इत्यत्र अदन्तत्वमपि अस्ति श्वशुर इत्यत्र अनुपूर्वी इति शकार वकार एतादृश अनुपूर्वी विशिष्टत्वमपि अस्ति। तर्हि अतयन् इति सूत्रे श्वशुर इति शब्दः प्राप्नोति किम् आधारीकृत्य अदन्तत्वम् आधारीकृत्य एव। तर्हि तत्पदं किम् अतयन् इति सूत्रे विद्यमानम् अत् इति तावत् वस्तुतः प्रथमं कथं नास्ति उपात्तं विद्यते उपात्तं नाम सूत्रे गृहीतं विद्यते परन्तु विशिष्य अर्थोपस्थापकं न सामान्यतया अर्थम् उपस्थापयति न तु विशेषेण। सामान्यतया अर्थोपस्थापकं नाम अदन्तं प्रातिपदिकं स्यात् इत्युक्ते सामान्यतया अर्थोपस्थापकं। श्वशुर इत्येवं स्यात् इत्युक्ते तथा नास्ति। श्वशुर इत्येवं श्वशुर इति प्रातिपदिकात् इत्युक्ते विशिष्य अर्थोपस्थापकं भवितुमर्हति तथा नास्ति। विशिष्टरूपं किञ्च तत् रूपं विशिष्टं नास्ति। अदन्तम् इति उक्ते तावत् विशिष्य अर्थोपस्थापकं विशिष्टं रूपं नास्ति। एवं च एतादृशं पदकार्यं यत्र नास्ति तत्र तावत् इयं परिभाषा न प्रवर्तते इति कारणात् अतयन् इति सूत्रे गौणमुख्यपरिभाषा न प्रवर्तते इत्युक्ते अदन्तात् प्रातिपदिकात् इत्यस्य मुख्यात् अदन्तात् प्रातिपदिकात् गौणात् अदन्तात् प्रातिपदिकात् इति उभयविध प्रातिपदिकात् अपत्यार्थे इन् प्रत्ययः भवति इति सूत्रार्थः अस्माभिः वर्णनीयः तत्र अथवा स्वीकर्तव्यः। तेन वास्तविकश्वशुरः विद्यते किल तत्रापि इन् प्रत्ययः श्वाशुरिः श्वशुरसदृशः विद्यते किल गौणः श्वशुरशब्दः अथवा सः श्वशुरपदार्थः तद्विषयेपि इन् प्रत्ययः एवञ्च उभयत्र श्वाशुरिः इति रूपं सिद्ध्यति। एवम् अस्माकं प्रयोगः विद्यते। एतादृशप्रयोगसाधनाय एव मया एवं व्याख्यातं मया इत्युक्ते नागेशभट्टैः प्रातिपदिकं किन्तु उपात्तं तद्वदति श्वशुरसदृशस्य अपत्यम् इत्यर्थके श्वाशुरिः इत्यादौ अतयन्यः सिद्धये उपात्तम् इत्यादि दलानि मया स्वीकृतानि। न च प्रातिपदिककार्यं तादृशम् इति वाच्यं। प्रातिपदिककार्यं तथा एव किल सः पृच्छति मया एव पाठितं पुनः वदामि। प्रातिपदिकम् इत्युक्ते अदन्तात् प्रातिपदिकात् इत्युक्ते प्रातिपदिक तत्र अनुपूर्वी मया अदन्त इति स्वीकृत्य उक्तम् अत्र प्रातिपदिक इति पदं स्वीकृत्य अत्र ग्रन्थे अस्ति। प्रातिपदिक इत्युक्ते तत्र अनुपूर्वी विद्यते एवञ्च तत् उपात्तं विशिष्य अर्थोपस्थापकं तत्र विशिष्टरूपमेव किल तत् इति सः पृच्छति। न च प्रातिपदिकपदं तादृशं तथा न च वाच्यं। किं कारणम् इत्युक्ते तेन हि प्रातिपदिकपदवत्वेन उपस्थितिः इति तस्य विशिष्य अर्थोपस्थापकत्व अभावात्। तत्र अदन्तं प्रातिपदिकम् इत्युक्ते किं नाम प्रातिपदिकम् इति प्रश्ने श्वशुर इदानीं शिव तद्वत् दशरथ इति अनेके शब्दाः उपस्थिताः भवन्ति। केन शब्देन
अदन्तप्रातिपदिका इति शब्देन एते सर्वेपि उपस्थिताः भवन्ति। परन्तु एते सर्वेपि तत्र श्वशुर इति आनुपूर्वीविशिष्टत्वेन हेतुना उपस्थिताः वा? न न, तत्र प्रातिपदिकशब्दवाच्यत्वम् अस्ति इति कारणात् अर्थं ददातु रप्रत्ययः प्रातिपदिकम् इति प्रातिपदिकत्वविशिष्टाः इति कारणात् एते शब्दाः उपस्थिताः भवन्ति इति सामान्यतया एव अर्थोपस्थितिः प्रातिपदिकात् इति सूत्रे विद्यमानप्रातिपदिकात् इति पदेन एतेषां शब्दानां सामान्यतया एव उपस्थितिः भवति, न तु विशेषेण। इत्युक्ते आनुपूर्वी एतादृश आनुपूर्वीविशिष्टादेव शब्दात् अयं प्रत्ययः इति तत्र नास्ति किल, तदेव उच्यते। न प्रातिपदिकपदं तादृशम् इति न च वाच्यं। तेन इत्युक्ते प्रातिपदिके इति पदेन हि प्रातिपदिकपदवत्वेन उपस्थितिः इति तस्य विशिष्य अर्थोपस्थापकत्व अभावात्। तर्हि किं स्यात्? अदन्तात् प्रातिपदिकात् इत्यत्र विशिष्य अर्थोपस्थितिः विद्यते इति यदि स्वीकुर्मः तर्हि सूत्रे निर्दिश्यमान प्रातिपदिक इति शब्दस्य प्रातिपदिक इत्येव अर्थः ग्राह्यः। श्वशुर, दशरथ इत्येते शब्दाः न ग्राह्याः। तर्हि कः अर्थः? प्रातिपदिक इति एकः शब्दः विद्यते किल, सः अदन्तः विद्यते किल। आम्, तस्मात् परत्र इन् प्रत्ययः भवति इत्यर्थः स्यात्, अनिष्टार्थः। प्रातिपदिकस्य अपत्यं पुमान् प्रातिपदिकिः इति स्यात्, प्रातिपदकिः इति स्यात्, दाशरथिः इतिवत्। तत् असाधु। अतः स तद्वदति प्रातिपदिक तेन हि प्रातिपदिकपदवत्वेन उपस्थितिः इति तस्य विशिष्य अर्थोपस्थापकत्व अभावात् एवं कश्चन विषयः उक्तः। अन्यः ननु तत्र गोभवत् इति एकः प्रयोगः। गोभवत् ततः पूर्वं तावत् ओत् इति सूत्रं तावत् अस्माभिः पठनीयं। तत्र व्याकरणशास्त्रे निपाताः इति केचन सन्ति। निपाताः प्राग्रीश्वरान् निपाताः चादयो सत्त्वे इति निपाताः इति केचन, बहूनां निपाताः इति संज्ञा। तत्र ऊर्यादि तत्र चादयो सत्त्वे इति एकः गणः। तस्मिन् गणे बहवः शब्दाः सन्ति। तत्र च, अ, इ, सु, स्म, तद्वत् अहो, अथो, उताहो, हो इत्येते शब्दाः। अथो, अहो, उताहो, हो, च, वा इत्येते बहवः शब्दाः सन्ति। एतेषां सर्वेषामपि किं नाम? निपाताः इति नाम। तदनन्तरं तन्मध्ये एव ऊर्यादिच्विडाचश्च इति एकं सूत्रं। च्विप्रत्ययान्ताः, च्वि इति एकः प्रत्ययः, च्विप्रत्ययान्ताः शब्दाः अपि निपातसंज्ञाः भवन्ति इति। अस्माकम् अत्र विषयः कः इत्युक्ते ओकारान्तनिपाताः। ओकारान्तनिपाताः के इत्युक्ते अहो, उताहो, हो इत्येते ओकारान्तनिपाताः। च्विप्रत्ययान्ताः कः इत्युक्ते गोभवत् इत्यत्र अगौः गौः समपद्यत इति गोभवत्। तत्र च्वि इति अभूत तद्भावे कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः इति तेन सूत्रेण च्विः इति प्रत्ययः भवति, सः सर्वलोपी। एवञ्च गोभवत् इति प्रयोगः। एवञ्च अहो, उताहो इत्यादयः सन्ति, गोभवत् इत्यपि अस्ति। तत्र एते निपाताः किल। प्रगृह्य संज्ञा इति अन्या काचन संज्ञा। तत्र किमस्ति? ओत् इति अस्ति। ओत् इत्युक्ते यः ओदन्तः अस्ति, ओदन्तः निपातः यः अस्ति, तस्य का संज्ञा इत्युक्ते प्रगृह्यमिति संज्ञा। इदानीम् ओदन्तः निपातः इत्युक्ते अहो, उताहो, हो इत्येते अपि ओकारान्ताः। चादिगणपठितत्वात् निपाताः, चादिगणपठितनिपातेषु ओदन्ताः इति कृत्वा एतेषां त्रीन् स्वीकुर्मः। अहो, उताहो, हो एतेषां प्रगृह्यमिति संज्ञा। गोभवत् इत्यत्र गो विद्यते किल, सः गोशब्दः च्विप्रत्ययान्तः इति कृत्वा च्विप्रत्ययान्तत्वात् निपातः इति कृत्वा तस्यापि प्रगृह्यसंज्ञा स्यात्। एवम् उभयोः प्रगृह्यसंज्ञा स्यात् किल इति प्रश्नः। इतः पूर्वं तदनन्तरं पठामः। श्रीगुरुभ्यो नमः।